अथ श्री गायत्री स्तोत्रम्। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात्। नमस्ते सूर्य संकासे सूर्य सावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते। अनंत कोटि ब्रह्मांड व्यापिनी ब्रह्मचारिणी नित्यानंदे महामाये परेशानी नमोस्तुते। त्वं ब्रह्मा त्वं हरिः साक्षात् रुद्रस्त्वं इंद्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वं अग्निरश्विनो भगः। पूषार्यमा मरुत्वांश च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः। रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुः सामवेदश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी। ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च। तद्सद् ब्रह्मस्वरूपा त्वं काञ्चित् सदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम्। सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात्। नमस्ते सूर्य संकासे सूर्य सावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते। अनंत कोटि ब्रह्मांड व्यापिनी ब्रह्मचारिणी नित्यानंदे महामाये परेशानी नमोस्तुते। त्वं ब्रह्मा त्वं हरिः साक्षात् रुद्रस्त्वं इंद्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वं अग्निरश्विनो भगः। पूषार्यमा मरुत्वांश च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः। रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुः सामवेदश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी। ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी। त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च। तद्सद् ब्रह्मस्वरूपा त्वं काञ्चित् सदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके। चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम्। सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात्। नमस्ते सूर्य संकासे सूर्य सावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते।
अनंत कोटि ब्रह्मांड व्यापिनी ब्रह्मचारिणी नित्यानंदे महामाये परेशानी नमोस्तुते। त्वं ब्रह्मा त्वं हरिः साक्षाद् रुद्रस्त्वं इंद्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वं अग्निरश्विनो भगः पूषार्यमा मरुत्वांश च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुः सामवेदश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च तद्सद् ब्रह्मस्वरूपा त्वं काञ्चित् सदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम् सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात् नमस्ते सूर्यसंकाशे सूर्यसावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते। अनंत कोटि ब्रह्मांड व्यापिनी ब्रह्मचारिणी नित्यानंदे महामाये परेशानी नमोस्तुते। त्वं ब्रह्मा त्वं हरिः साक्षाद् रुद्रस्त्वं इंद्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वं अग्निरश्विनो भगः पूषार्यमा मरुत्वांश च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुः सामवेदश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च तद्सद् ब्रह्मस्वरूपा त्वं काञ्चित् सदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम् सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात् नमस्ते सूर्यसंकाशे सूर्यसावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते। अनंत कोटि ब्रह्मांड व्यापिनी ब्रह्मचारिणी नित्यानंदे महामाये परेशानी नमोस्तुते। त्वं ब्रह्मा त्वं हरिः साक्षाद् रुद्रस्त्वं इंद्रदेवता
नेत्रस्त्वं वरुणस्त्वं च त्वम् अग्निरश्विनो भगः पूषार्यमा मरुत्वांश च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुः सामवेदश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च तद्सद् ब्रह्मस्वरूपा त्वं काञ्चित् सदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम् सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात् नमस्ते सूर्यसङ्कासे सूर्यसावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते अनन्तकोटि ब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोस्तुते त्वं ब्रह्मा त्वं हरिः साक्षाद् रुद्रस्त्वम् इन्द्रदेवता नेत्रस्त्वं वरुणस्त्वं च त्वम् अग्निरश्विनो भगः पूषार्यमा मरुत्वांश च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुः सामवेदश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च तद्सद् ब्रह्मस्वरूपा त्वं काञ्चित् सदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम् सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात् नमस्ते सूर्यसङ्कासे सूर्यसावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते अनन्तकोटि ब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोस्तुते त्वं ब्रह्मा त्वं हरिः साक्षाद् रुद्रस्त्वम् इन्द्रदेवता नेत्रस्त्वं वरुणस्त्वं च त्वम् अग्निरश्विनो भगः पूषार्यमा मरुत्वांश च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुः सामवेदश्च
अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरे ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च तद्सद् ब्रह्मस्वरूपा त्वं काञ्चित् सदसदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम् सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात् नमस्ते सूर्यसङ्कासे सूर्यसावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते अनन्तकोटि ब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोस्तुते त्वं ब्रह्मा त्वं हरिः साक्षात् रुद्रस्त्वं इन्द्रदेवता नेत्रस्त्वं वरुणस्त्वं च त्वम् अग्निरश्विनो भगः पूषार्यमा मरुत्वांश च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुस्सामवेदश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरे ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च तद्सद् ब्रह्मस्वरूपा त्वं काञ्चित् सदसदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम् सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात् नमस्ते सूर्यसङ्कासे सूर्यसावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते अनन्तकोटि ब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोस्तुते त्वं ब्रह्मा त्वं हरिः साक्षात् रुद्रस्त्वं इन्द्रदेवता नेत्रस्त्वं वरुणस्त्वं च त्वम् अग्निरश्विनो भगः पूषार्यमा मरुत्वांश च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुस्सामवेदश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरे ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च तद्सद् ब्रह्मस्वरूपा त्वं
काञ्चित् सदसदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम् सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात् नमस्ते सूर्यसङ्कासे सूर्यसावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते अनन्तकोटि ब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोस्तुते त्वं ब्रह्मा त्वं हरिः साक्षाद् रुद्रस्त्वम् इन्द्रदेवता नेत्रस्त्वं वरुणस्त्वं च त्वम् अग्निरश्विनो भगः पूषार्यमा मरुत्वांश्च च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुःसामवेदश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च तद्सद्ब्रह्मस्वरूपा त्वं काञ्चित् सदसदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम् सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरे अजरे अमरे मातस्त्राहि मां भवसागरात् नमस्ते सूर्यसङ्कासे सूर्यसावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर नमोस्तुते अनन्तकोटि ब्रह्माण्ड व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोस्तुते त्वं ब्रह्मा त्वं हरिः साक्षाद् रुद्रस्त्वम् इन्द्रदेवता नेत्रस्त्वं वरुणस्त्वं च त्वम् अग्निरश्विनो भगः पूषार्यमा मरुत्वांश्च च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षाश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुःसामवेदश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च मन्त्राणि महागम्मतानि च तद्सद्ब्रह्मस्वरूपा त्वं काञ्चित् सदसदात्मिका परात् परेशि गायत्री नमस्ते मातरम्बिके चन्द्रे कलात्मिके नित्ये कालरात्रिष्वधेश्वरे स्वाहाकारे गनिवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहम्
सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वशतकर्मशतानि च मत्तो जातानि देवेशि त्वं क्षम्यस्व दिने दिने।